इदं पुनराचमनीयम् उच्छिष्टोऽपि शुचिर्वापि यस्य स्मरणमात्रातः शुद्धिमाप्नोति तस्मै ते पुनराचमनीयकम्। परमानन्दबोधाभिमाननिजमूर्तये साङ्गोपाङ्गमिदं स्नानं कल्पयामि अहमीशते। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। नित्यानन्दं नौमि सर्वानन्दकरं परं हरिनामप्रदं देवम् अवधूतं शिरोमणि। अनर्पितशरीर चिरात् करुणयावतीर्णः खलो समर्पयितुं मुन्नतोज्ज्वलरसां स्वभक्तिश्रियम्। हरिः पुरटसुन्दरद्युतिकदम्बसन्दीपितः सदा हृदयकन्दरे स्फुरतो वा शचीनन्दनः। नमो महावदन्याय कृष्णप्रेमप्रदायते कृष्णाय कृष्णचैतन्य नाम्ने गौरत्विषे नमः। जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत